कृष्ण नारायणं वन्दे कृष्णं वन्दे भजप्रियं कृष्णं द्वैतायनं वन्दे कृष्णं वन्दे तथासुतं वसुदेवसुतं देवं कंसचाङ्गुलमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं माघ कृष्ण शर्तिला एकादशी युधिष्ठिर उवाच साधु कृष्ण जगन्नाथ आदिदेव जगत्पते कथय स्वप्रसादेन कृपां कुरु ममोपरि। माघस्य कृणपक्षे तु कालचैकादशी भवे किं नाम को विधिस्तस्य एतद्विस्तरतो वद। श्रीभगवान् उवाच शृणुत्वं नृपसादुल कृष्णमाघस्य या भवेत् शर्तिला नाम विख्यात सर्वपाप प्रणाशिनी। शर्तिलायाः शृणु स्वतु कथां पापहरां शुभां यां पुलस्थ्यो मुनिश्रेष्ठो दालभ्यं प्रतिचोक्तवान्। दालभ्यो उवाच मर्त्यलोक मनु प्राप्तः पापं कुर्वन्ति जन्तवः। ब्रह्महत्यादि पापैश्च युक्ता ये विविधादिभिः परद्रव्यापहाराश्च परव्यसनमोहितः कथं न यान्ति नरकं ब्रह्मं सद्बोहितत्वतः। अनायासेन भगवन् दानेनाल्पेन केनचित् पापं प्रशमनं याति ये तन्मे वक्तुमर्हसि। पुलस्त्य उवाच साधु साधु महाभाग गुह्यमेतत् सदुसुदुर्लभं यन्न कस्यचिदाख्यातं विष्णुब्रह्मेन्द्र दैवतैः। तदहं कथैकस्य मित्वया पृष्ट्व द्विजतमः। माघमासे तु सम्प्राप्ते शुचिस्नात जितेन्द्रियः कामक्रोधाभिमानेश्च लोभपैशून्यवर्जितः। देवदेवं च संस्मृत्य पादौ प्रक्षाल्यवारिभिः भूमावपतितं गृह्य गोमयं तत्र मानवः। तिलान् प्रक्षिप्य कार्पांसं पिण्डिकाश्चैव कारयत् अष्टोत्तरशतं चैव नात्र कार्यविचारणा। ततो माघे च सम्प्राप्य ह्यासाढ्यं भवेद्यदि मूलं वा कृष्णपक्षस्य एकादशी नियमांस्ततः। गृह्णीयात् पुण्यकाले च विधानं तत्र मे शृणु देवदेवं समभ्यर्च्य सुस्नातः प्रयतः शुचिः। कृष्णनामानि सङ्कीर्त्य पुनः प्रस्खलितादिषु रात्रौ जागरणं कुर्यात् दादौ होमं च कारयत्। हरिहरि अर्चये देवदेवेशं द्वितीये निपुनर्हरिं चन्दनागुरुकर्पूरैर्नैवेद्यं कृतसं कृशरं तथा संस्मृत्य नाम्ना चततः कृष्णाख्येन पुनः पुनः। कुष्माण्डैर्नारिकेलैश्च ह्यथवा बीजपूरकैः सर्वाभावेऽपि विप्रेन्द्रशास्त्रपूर्वफलैर्वृतम् अर्घं दद्याद्विधानेन पूजयित्वा जनार्दनं। कृष्णकृपालुस्तो मगतीनां गतिर्भव संसाराणवमग्नानां प्रसीदपुरुषोत्तम। नमस्ते पुण्डरीकाक्ष नमस्ते विश्वभावन सुब्रह्मण्य नमस्तेऽस्तु महापुरुषपूर्वज। गृहाणार्घ्यं मया दत्तं लक्ष्म्या सह जगत्पते इत्यर्घमन्त्रः ततस्तु पूजयत् विप्र मुदकुम्भं प्रदापयत् छत्रोपानवस्त्रैश्च कृष्णो मे प्रियतामिति। कृष्णाधेनुः प्रदातव्या यथाशक्ति द्विजोत्तमे तिलपात्रं द्विजश्रेष्ठ दद्यात् पात्रविचक्षणः। स्नानेः प्रासनके शस्तस्तथा कृष्णतिलामुने तान् प्रदद्यात् प्रयत्नेन यथाशक्ति द्विजोत्तमे तिलप्ररोहयाः क्षेत्रे यावत् सङ्ख्यास्तिलद्विज तावद् वर्षसहस्राणि स्वर्गलोके महीयते। तिलस्नायी तिलोद्वर्ति तिलहोमी तिलोदकी तिलदाता च भोक्ता च षट्तिलः पापनाशनः। नारदवाच कृष्णकृष्ण महाबाहो नमस्ते विश्वभावन षट्तिल एकादशीभूतं कीदृशं फलमस्ति वै। सोपाख्यानं मम ब्रूहि यदि तुष्टोऽसि यादव। श्रीकृष्ण उवाच शिवराजन् यथा वृत्तं दृष्टं तत् कथयामि ते। मर्त्यलोके पुरा ह्यासन् ब्राह्मणे काच नारद ब्रह्मचर्या रता नित्यं देवपूजा रता सदा।
मासु उपवास निरता मम भक्ता च सर्वदा कृष्ण उपवास संयुक्ता मम पूजा परायणा शरीरम क्लेशितम चैव उपवासे द्विजोत्तम देवानां ब्राह्मणानां च कुमारीणां च भक्तितः गृहादिकं प्रयच्छन्ति सर्वकालं महासति अतिकृष्णरता साधु सर्वकालं तु वैद्विजय न दत्ता भिक्षुके भिक्षा ब्राह्मणान् च तर्पिता ततः कालेन महता मया वै चिन्तितं द्विजय शुद्धमस्याः शरीरं हि व्रत हि कृष्णेन संशयः अचितो वैष्णवो लोक कायक्लेशेन वैतया न दत्त मन्मदानं हि येन तृप्तिः परा भवेत् एवं ज्ञात्वा अहं ब्रह्मन् मर्त्यलोकमुपागतः कपालं रूपमास्थाय भिक्षापात्रे च याचिता कस्मात् त्वमागतो ब्रह्मन् क्व या श्रीमदमे कृतः पुनरेव मया प्रोक्तं देहि भिक्षां च सुन्दरी तया कोपेन महता मृत्पीः तया कोपेन महता मृत्पिण्डस्ताम्रभाजने क्षिप्तो यावदहं ब्रह्मन् पुनः स्वर्गं गतो द्विज ततः कालेन महता तापसी सुमहाव्रता सदेहा स्वर्गमायात व्रतचर्या प्रभावत मृत्पिण्डिका प्रदानेन गृहं प्राप्तं मनोरमं सञ्जातं च विप्रसे धान्यराशि विवर्जितं गृहं यावन् निरीक्षेत न किञ्चित् तत्र पश्यति तावद् गृहादिनिष्क्रान्ता ममान्ते चागता द्विज क्रोधेन महता विष्टमिदं वचनम् अब्रवीत् मया व्रतैश्च कृष्णैश्च उपवासैरनेकशः पूजया राधितो देवः सर्वलोकस्य पालकः न तत्र दृश्यते किञ्चित् गृहे मम जनार्दन ततस्तोक्तं मया तस्यै गृहं गच्छ महाव्रते आगमिष्यन्ति सुतरां कौतूहलसमन्वितः देवपत्न्यो हि द्रष्टुं त्वां देहपत्यो हि द्रष्टुं त्वां विस्मयाभिसमन्वितः द्वारं नोद्घाटय द्वारं नोद्घाटय द्वारं नोद्घाटय विना सतिला पुण्यवाचनात् एव मुक्ता मया सा तु गता वै मानसी तदा अत्यन्तरे समायात देवपत्न्यश्च बाडव ताभिश्च कथितं तत्र त्वां द्रष्टुं हि समागतः द्वारम् उद्घाटय स्वाद्य त्वां प्रपश्याम भोजने मानुष्युवाच यदि मद्दर्शनं यदि मद्दर्शनं कार्यं सत्यं वाच्यं विशेषतः शर्तिलाया व्रतं पुण्यं द्वारोद्घाटनकारणात् श्रीकृष्ण उवाच एका पिना वद तत्र शर्तिलैकादशी व्रतम् अन्यया कथितं तत्र द्रष्टव्या मानुषी मया ततो द्वारं समुद्घाट्य दृष्टा ताभिश्च मानुषी न देवी न च गन्धर्वी नासुरी न च पन्नगी दृष्टा पूर्वं तथा नारी यादृशी यां विदर्शः देवीनामुपदेशेन शर्तिलाया व्रतं कृतं मानुष्या सत्यव्रतया भुक्तिमुक्तिफलप्रदं रूपकान्तिसमायुक्ता क्षणेन समवापसा धनं धान्यं च वस्त्रादि सुवर्णं रौप्यमेव च भवनं सर्वसम्पन्नं शर्तिलायाः प्रभावत रूपकान्तिसमायुक्ता क्षणेन समपद्यत अतितृष्णा न कर्तव्य वित्तसाठ्यं विवर्जयत आत्मवित्तानुसारेण तिलान् वस्त्राणि दापयत लभते चैव मारोग्यं नरो जन्मनि जन्मनि न दारिद्र्यं न कष्टत्वं न च दौर्भाग्यमेव च सम्भवेद् वै द्विजः श्रेष्ठ शर्तिला समुपोषणात् अनेन विधिना भूपतिलदाता न संशयः मुच्यते पातकैः सर्वैरनायासेन मानवः दानं च विधिवत् पात्रे सर्वपातकनाशनं नानर्थः कश्चिन्नायासः शरीरे नृपसतम इति श्रीपाद महापुराणे पञ्चपञ्चाशतसहस्रां संहितायाम् उत्तरखण्डे उमापति उमापति नारदसंवादे माघकृष्ण शर्तिला एकादशी नाम द्विचत्वारिंशोऽध्यायः श्रीहरये नमः भक्तिसुतौतौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विरासी श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति।
Govinda Govinda Hare Murare Govinda Govinda Mukunda Krishna Govinda Govinda Rathanga Pani Govinda Damodara Madhaveti Maha Shukla Jaya Ekadasi Tri Yudhishthira Uvacha Sadhu Krishna Taya Prokta Madhi Devo Bhavan Prabho Swetaja Andasaiva Udhvija Sajara Yujaha तेषां कर्ता विकर्ता त्वं पालकः क्षयकारकः मागस्य कृष्णपक्षे तु सतिला कथिता त्वया शुक्ले च का भवेद् देव कथयस्व प्रसादतः किं नाम को विदिष्टस्यः को देवस्तत्र पूज्यते श्रीकृष्ण उवाच कथयिष्यामि राजेन्द्र शुक्ले माघस्य या भवेद् जया नामेति विख्याता सर्वपापहरा परा अपवित्रा पापहन्त्री च कामदामोक्षदानृणां ब्रह्महत्यापहन्त्री च पिशाचत्वविनाशिनी नयि तस्याप्रते चीर्णे प्रेतत्वं जायते नृणां नातः परतरा काचित् पापग्नि मोक्षदायिनी एतस्मात् कारणात् राजन् कर्तव्या सा प्रयत्नतः श्रूय श्रूयतां राजसादुलकथा पौराणिकी शुभा पञ्च पङ्कजे च पुराणेश्य महिमा कथितो मया एकदानः कलोके वै इन्द्रो राज्यं चकारः देवास्तत्र सुखेनैव निवसन्ति मनोरमे पीयूष पान निरता अप्सरो गणसेविताः नन्दनन्तु वनं तत्र पारिजातोपसेवितं रमयन्ति रमन्तेऽत्र अप्सरोभिर्दिवौकसः एकदा रममाणोऽसौ देवेन्द्रः स्वेच्छया नृप नर्तयामास वै हर्षात् पञ्चाशत्कोटिनायकः गन्धर्वास्तत्र गायन्ति गन्धर्वः पुष्पदन्तकः चित्रसेन अस्तु तत्रैव चित्रसेन सुता तथा मालिनी अति च नाम्ना तु चित्रसेनस्य योषिता मालिन्यास्तु समुत्पन्ना पुष्पदन्ती च नामतः पुष्पदन्तस्य पुत्रोऽसौ माल्यवान् नाम नामतः पुष्पदन्त्याश्च रूपेण माल्यवानतिमोहितः तया एवं कटाक्षैश्च माल्यवांश्च वशीकृतः लावण्यं रूपसम्पन्नं तस्याः रूपं निशामय बाहु तस्याश्च कामेन कण्ठपाशौ कृता विव कर्णायते तु नयने रक्तान्ते घूर्णिते तथा कर्णौ तु शोभनौ तस्याः कुण्डलाभ्यां नृपोत्तम कम्बुग्रीवायुता सैव दिव्याभरणभूषिता पीनोन्नतौ कुचौ तस्यास्तौ हेम कलशाविव मध्यम श्यामं चचार वंग्या मुष्टिग्राह्य मनोत्तमं नितम्बौ विस्तृतौ चास्य विस्तीर्णा जघनस्थली चरणौ शोभमानौ च रक्तोत्पलसमद्युति ईदृश्या पुष्यवत्याश माल्यवानतिमोहितः शक्रस्य परितोषाय नृत्यार्थं तौ समागतौ गायमानौ तु तौ तत्र अप्सरो गणसेवितौ मदनाभिपरीताङ्गौ पुष्पदन्ती च माल्यवान् परस्परानुरागेण व्यामोहवशमागतौ न शुद्धगानं गायेतां चित्तभ्रमसमन्वितौ बद्धदृष्टि तथा अन्योन्यं काम बाणवशं गतौ ज्ञात्वा लेखर्षवस्तत्र सङ्गतं मानसन्तयः तालक्रियामानलोपात् तथा गीतविसर्जनात् चिन्तयित्वा तु मघवा ह्यवमानं तथात्मनः कुपितस्ततयोरर्थे शापं दास्यन्निदं जगौ धिग्धिगां पतितौ मूढा वाज्ञाभङ्गकृतौ मम युवां पिशाचौ भवतां दम्पती भावधारिणौ मर्त्यलोकमनुप्राप्तौ भुञ्जानौ कर्मणः फलम् एवं मघवता सप्ता भूभौ दुःखित मानसौ हिमवन्तं गिरिं प्राप्ता विन्द्रशापाद् विमोहितौ उभौ पिशाचतां प्राप्तौ दारुणं दुःखमेव च सन्तप्त मानसौ तत्र हिमकृच्छगता भुभौ गन्धर्वत्वमप्सरस्त्वं न जानीतो विमोहितौ पीड्यमानौ निदाघेन देहपातकजेन च न निशायां सुखं शान्तिं लभेते कर्मपीडितौ न परस्परं बाधमानौ चेरतुर्गिरिगह्वरे पीड्यमानौ तुषितेन तुषारप्रभवेन तौ दन्तघर्षं प्रकुर्वाणौ रोमाञ्चितवपुर्धरौ ऊचे पिशाचः सत
दातां पत्नीं स्वां पिशाचिकां किमनल्पकृतं पापं दारुणं रोमहर्षणं येन प्राप्तं पिशाचत्वं स्वेन दुष्कृतकर्मणा नरकं दारुणं मत्वा पिशाचत्वं च दुःखदं तस्मात् सर्वप्रयत्नेन पातकं न समाचरेत् इति चिन्ता परौ तत्र तावास्तां दुःखकर्षितौ दैवयोगातयोः प्राप्ता माघशैकादशी तिथिः जया नामेति विख्याता तिथीनामुत्तमा तिथिः तस्मिन् दिने तु सम्प्राप्ते तावाहारविवर्जितौ आसाते तत्र नृपते जलपानविवर्जितौ न कृतो जीवघातश्च न पत्रफलभक्षणम् अश्वत्थस्य समीपे तौ सर्वदा दुःखसंयुतौ रविरस्तं गतो राजंस्तथैव स्थितयोस्तयोः प्राप्ता चैव निशा घोरा दारुणा प्राणहारिणी देवमानौ ततस्तौ ऊतु ततः सुषुपतः छितौ परस्परेण संलग्नौ गात्रयोर्भुजयोरपि न निद्रा नरतन्त्र न तौ सौख्यमविन्दताम् एवं तौ राजसादूलशापेन्द्रस्य पीडितौ इत्थं तयोर्दुःखितयोर्निर्जगामनिशिथिन्थिनी मार्तण्ड उदयं प्राप्तो द्वादशी दिवसागमे मया तु राजसादूल तयोर्मुक्तिर्हृता हृदि जयायाः सुकृतं चीर्णं रात्रौ जागरणं कृतं तस्मात् व्रतप्रभावाच यथा जातं तथा शृणु द्वादशी दिवसे प्राप्ते तथा चीर्णे जया व्रते विष्णोः प्रभावान्निपते पिशाचत्वं तयोर्गतिम् पुष्पदन्तीः माल्यवतौ पूर्वरूपौ बभूवतुः पुरातनस्नेहयुतौ पूर्वालङ्कारधारिणौ विमानमधिरूढौ तौ गतौ नाके मनोरमे देवेन्द्रस्याग्रतो गत्वा प्रणामं चकतुर्मुदा तथा विधौ तु तौ दृष्ट्वा मोघवा विस्मितो ब्रवीद इन्द्र उवाच वदतं केन पुण्येन पिशाचत्वं हि वां गतौ मम शापं च सम्प्राप्तौ केन देवेन मोचित माल्यवानुवाच वासुदेव प्रसादेन जयायास्तु गत्नेन च पिशाचत्वं गतं स्वामीं स्तव भक्ति प्रभावतः इति श्रुत्वा तु मघवा प्रत्युवाच पुनस्तथा पवित्रो पावनौ जातो वन्दनीयौ ममापि च हरिवासरकर्तारो विष्णुभक्तिपरायणो हरिवासरसंलीना ये च कृष्णपरायणः अस्माकमपि मर्त्यास्ते पूज्याश्चैव न संशयः विहरस्व यथा सौख्यं पुष्पदन्त्यासुरालये कृष्ण उवाच एतस्मात् कारणात् राजन् कर्तव्यो हरिदासरः जयातु राजसादूल ब्रह्महत्यापहारिणी सर्वदानानि तेनैव सर्वयज्ञा अशेषतः दत्ता निकारितासैव जयायास्तु व्रतं कृतं कल्पकोटिर्भवेत् तावद् वैकुण्ठे मोदते ध्रुवं पठनात् श्रवणात् राजन् नग्निष्टोम फलं लभेत् इति श्रीपादमे महापुराणे पञ्चपञ्चाशास्त्र्यं संहितायाम् उत्तरखण्डे उमापति नारद संवादे माघशुक्लजया एकादशी महात्म्यं नाम त्रिचत्वारिंशोऽध्यायः श्रीहरये नमः भक्तिसुतौ तौ तरुणौ गृहीत्वा प्रेमैकरूपाशासा विरासि श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणे गोविंद दामोदर माधवेति बोलिए श्री वृंदावन बिहारी लाल की जय एकादशी महामंत्री जय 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 श्री राधे श्याम हर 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 महादेव।